पाशाकुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकां दुधां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्या स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते अग्नया यस्यान्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यते तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते अग्नया अनन्ता अलक्ष्या अजा जैका नैका इति मंत्रणां मातृका देवी शब्दानां ज्ञान रूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्य साक्षिणी यस्या परतरं नास्ति सेसा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचार विघातिनीं नमामि भवभीतोऽहं संसारार्णवतारिणीं इदमथर्वशीर्षं योधिते सपञ्च पुरश्चर्या विधिस्मृत दशवारं पठेद्यस्तु सद्य पापे प्रमुच्यते महादुर्गाणि तरति महादेव्या प्रसादतः सायं ध्यानो दिवस्कृतं पापं नाशयति प्रातर्ध्यानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरिसन्ध्यायां जप्त्वा वाक्शुद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमाश्विन्यां महादेवी सन्निधो जप्त्वा स महामृत्युं तरति स महामृत्युं तरति य एवं वेद एवं उपनिषद ओम भद्रं कर्णे श्रृणुयाम देवा भद्रं पश्येमक्षभिर्यजत्रा स्थिरेरङ्गे सुष्टुवागुसस्तनभिर्व्यशेम देवहितं यदायुः ॐ स्वस्ति नेन्द्रो रथस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमी स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः सर्वार्ष्ट शान्तिर्भवतु ओम। Mm-hmm.